ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं तावत् वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु अपत्याधिकारप्रकरणे भवामः। अस्य प्रकरणस्य अस्माकं क्रमे 43 पाठः गतपाठः प्रवृत्तः। तस्मिन् 43 पाठे सर्वादौ अस्माभिः सूत्रं पठितम् अतश्च इति। तेन उक्तं तद्राजस्य अकारस्य नाम तद्राजसंज्ञकानां प्रत्ययानां यः अकारः अवशिष्यते तस्य स्त्रियां लुक् भवति। शूरसेनी मद्री इति उदाहरणद्वयं साधितम्। माद्रीसुतौ इति तत्र महाभारते माद्री काचित् प्रसिद्धा वर्तते खलु। तस्याः द्वौ सुतौ नकुलः सहदेवश्च पाण्डोः द्वितीया पत्नी। अतः माद्री इति प्रयोगः अपि तत्र भर्गादित्वात् साधितः दीक्षितेन। ह्रस्वः एव पाठः इति तु हरदत्तः कथयति, नाम मद्री इत्येव भवतु। तदनन्तरम् अस्माभिः सूत्रमारब्धं न प्राच्यभर्गादियौधेयादिभ्यः इति। सूत्रस्य अर्थः ज्ञातः। नाम प्राच्य आदयः ये सन्ति तेभ्यः तद्राजस्य लुक् न भवति, नाम अतश्च इत्यस्य निषेधः एतेन क्रियते। नाम अत्र तद्राजसंज्ञकः प्रत्ययः तिष्ठत्येव। तत्र प्राच्यवाचकेभ्यः क्रमशः रूपाणि अस्माभिः दृष्टानि। पाञ्चाली, वैदर्भी, आङ्गी, वाङ्गी, मागधी इत्यादीनि। ततः भर्गादिगणे पठितानां शब्दानां द्वित्राणि रूपाणि दृष्टानि। भार्गी, कारूषी, कैकेयी इति। तत्र कैकेयी इत्यपि प्रयोगः भवति। पुंयोगादाख्यायाम् इत्यनेन ङीषि सति जन्यजनकभावलक्षणे ङीषि केकयी इत्यपि तत्र प्रयोगः भवति। एवं खलु। एवञ्च तत्र अस्माभिः रूपद्वयं साधितं गतपाठे। तत्र रूपयोः द्वयोः तत्र इदमपि अवधानं कर्तव्यं। पश्यन्तु, कैकेयी इत्यत्र मध्ये शब्दस्य द्वितीयः ककारः अस्ति खलु। ततः परतः एकारः अस्ति। तत्र कैकेयः कः? केकयराजः। केकयप्रान्तस्य राजा कैकेयः, तस्याः अपत्यं स्त्री इति विग्रहं यदि कुर्मः तर्हि मध्ये एकारः श्रूयते। द्वितीयः यः प्रयोगः कृतः अस्माभिः कैकेयी इति, तत्र द्वितीये प्रयोगे केकयी इति प्रयोगः खलु साधितः अस्माभिः। तत्र मध्ये यः ककारः अस्ति ततः परतः अकारः अस्ति, एकारः नास्ति। अतः तत्रापि अवधानं कर्तव्यम्। एवं खलु। तत्र केकयशब्दात् नाम केकयशब्दादेव तत्र जन्यजनकलक्षणभावे जन्यजनकभावलक्षणे पुंयोगे ङीष् वक्तव्यः। अतः इदं शब्दद्वये अपि वैलक्षण्यं किञ्चन वर्तते। अतः अत्र अवधानं कर्तव्यं। कैकेयी तत्र मूलशब्दः कैकेय इति स्वीक्रियते। कैकयी इत्यत्र मूलशब्दः केकय इति स्वीक्रियते। अतः मध्ये
यः शब्दद्वयेपि ककारः वर्तते तस्मात् ककारात् परतः तत्र एकस्मिन् प्रयोगे एकारः वर्तते, अपरस्मिन् प्रयोगे एकारः नास्ति। अतः अत्र लेखनादिदोषः नास्ति। एषः पाठः युज्यते, उभयथापि प्रयोगः दृश्यते। कैकेयी इत्यपि केकयी इत्यपि। अतः तत्र एवं रीत्या प्रयोगद्वयमपि दृश्यते। कोशेषु अपि एतत् प्रयोगद्वयमपि वर्तते। अतः एवं रीत्या युक्त्या अस्माभिः तत्र प्रयोगद्वयं साधितं। ततः परम् अस्माभिः यौधेयादिगणे पठितेभ्यः शब्देभ्यः लुकः प्रतिषेधः वक्तुम् आरब्धः वर्तते। तत्र रूपाणि साधनीयानि सन्ति। यौधेयी, शौक्रेयी इति रूपद्वयं साधनीयं वर्तते। तत्र यौधेयी शौक्रेयी इत्यस्य पृष्ठभूमौ नाम मूलतः परमप्रकृतितः आरभ्य तत्र रूपसिद्धिम् आरब्धवान् अस्ति व्याख्याता। तत्र अस्माभिः यथा गतपाठस्य अन्ते पठितमेव व्याख्यायाः पङ्क्तिः इत्थमासीत्। अथ यौधेयादिभ्यः लुक् प्रतिषेधं दर्शयितुमाह युधा शुक्रा इत्यादिना इति। तर्हि तत्र मूले उक्तं खलु किं युधा शुक्रा आभ्यां द्व्यचः इति ढक्, नाम आभ्यां ढक् इति प्रत्ययः भवति इत्यर्थः। इतः अग्रे अस्माभिः यौधेयी इत्यादिशब्दानां रूपसिद्धिः कर्तव्या वर्तते। एतावान् विषयः अस्माभिः गतपाठे पठितः। एवञ्च तद्धित अपत्याधिकारप्रकरणस्य एषः 44 पाठः, नैव 43 पाठः जातः। अद्य 44 पाठः अपत्याधिकारप्रकरणस्य भवति आरब्धः। किं कथयति व्याख्याता अग्रे? युधायाः अपत्यं शुक्रायाः अपत्यम् इति विग्रहे तन्नामिकाणं बाधित्वा, तन्नामिकाण अस्माभिः पूर्वं पठितः एव किल, तद् सूत्रमपि अस्माभिः स्मर्येत। तत्सूत्रमित्थम् अवृद्धाभ्यो नदीमानुषीभ्यस्तन्नामिकाभ्यः इति प्राक् अस्माभिः पठितमेव। तेन अत्र अणप्राप्तः, परन्तु द्व्यचः इति ढकि, तस्य अपवादः द्व्यचः इत्यपि अस्माभिः पठितं। तेन ढकि ए आदेशे तर्हि का स्थितिः जाता? शुभ्रा ढक् अपि च युधा ढक्, एवं किल? नैव, युधा ढक् शुक्रा ढक्, युधा शुक्रा इति शब्दद्वयम् अस्माभिः स्वीकृतं वर्तते। कथयति ए आदेशे, नाम ढकः स्थाने ए आदेशः भवति। शुभ्रा क्षन्तव्यं युधा एय शुक्रा एय इत्यवस्थायां यस्येति च इति अकारलोपे अर्थात् आकारलोपे, अकारेण आकारस्यापि ग्रहणं भवति, आदिवृद्धिः अपि। यौध एय शौकृ एय, एवं च यौधेयशब्दः सम्पन्नः, शौक्रेयश्च शब्दः सम्पन्नः। तत्र कथयति व्याख्याता यौधेयशब्दात् शौक्रेयशब्दाच्च पर्श्वादियौधेयादिभ्योऽणयुम् इति स्वार्थे तद्राजसंज्ञके, नाम एतत् प्रत्ययद्वयं स्वार्थे भवति। सम्यक्। पाञ्चमिके अञ्, नाम एतेन सूत्रेण अञ् इति प्रत्ययः भवति। पञ्चमाध्याये इदं सूत्रम् अस्माभिः पठिष्यते। पञ्चमाध्यायस्य तृतीयपादस्य 17-शततमं सूत्रम् इदं भवति।
परश्वाद्यौधेयादिभ्यो णयम् इति। यौधेयादयश्च अत्र अस्माभिः पठिता एव। तत्र तेन स्वार्थे तद्राजसंज्ञके पाञ्चमिके ऐ नाम एतेन यः प्रत्ययः क्रियते सः स्वार्थिकः, नाम स्वार्थे विधीयते, परन्तु तद्राजसंज्ञकः च सः भवति इति तत्रैव स्पष्टीभविष्यति। पाञ्चमिके ऐ नाम पञ्चमाध्यायस्थः यः ऐ एतेन सूत्रेण विधीयते, तेन ऐ प्रत्ययः विधीयते। तर्हि का स्थितिः जाता? शौक्रेय ऐ, यौधेय ऐ, शौक्रेय ऐ। कथयति यस्येति चेति अकारलोपे, यस्येति चैत्यनेन यौधेय इत्यत्र यकारात् परतः यः अकारः अस्ति तस्य लोपः भवति। शौक्रेय इत्यत्रापि यकारात् परतः यः अकारः अस्ति तस्यापि लोपः भवति। कथयति शारङ्गर्वाद्ययो ङीन् इति ङीनि, अयन्तात् ङीन् खलु स्वीकृतः। अतः तत्र यौधेय इ, शौक्रेय इ। कथयति यौधेयी शौक्रेयी इति रूपम् इति भावः। नाम ततः परमपि तत्र पुनः यस्येति चैत्यनेन अकारयोः लोपः भवति। यौधेयि इ यौधेयी, शौक्रेयि इ शौक्रेयी इति। तदनन्तरं सुपः उत्पत्तिः भवति, हल्ङ्याजना सोर्लोपः भवति। शौक्रेयी यौधेयी, यौधेयी शौक्रेयी इति रूपद्वयं सिद्ध्यति। सम्यक्। एवञ्च काचित् विशिष्टा प्रक्रिया अत्र वर्तते। अञः अत्र अपेक्षा ङीनर्थं वर्तते, नाम ङीन् इति प्रत्ययः अयन्तत्वात् भवतु इति। एवञ्च शूरसेनी इति यदुपरि उक्तं खलु, तत्र किम् उक्तवान्? अयो लुकि प्रत्ययलक्षणमाश्रित्य अपत्यप्रत्ययान्तत्वेन जातित्वात् ङीष् इति। तर्हि तत्रापि अयन्तत्वात् अस्माभिः ङीन् आश्रयणीयः। अतः उभयत्रापि तुलना कर्तव्या। पूर्वम् अयन्तत्वात् जातित्वात् ङीष् इति वदति, अत्र अयन्तत्वात् ङीनं वदति। यथा शूरसेन इति प्रयोगः तद्वदेव यौधेयी अथवा शौक्रेयी इत्यपि अस्ति एव खलु। अतः पूर्वं जातित्वात् ङीनं ङीषं वदति, अत्र अयन्तत्वात् ङीनं वदति इति चेत् तत्र एकरूपता इव न दृश्यते। अतः एव टीकान्तरेण मया या अन्या टीका ह्यः दृष्टा, तत्र अतः एव तेन विचिन्त्य अयन्तत्वात् आदौ एव शूरसेनी इत्यत्रापि ङीन् प्रत्ययः एव विहितः शारङ्गर्वाद्ययो ङीन् इत्यनेन। अतः अयमपि विषयः स्पष्टतां याति एतेन विवरणेन। यतः अत्र मूलेपि स्वयमेव उक्तं खलु, पश्यन्तु। तत्र ततः स्वार्थे परश्वाद्यौधेयादिभ्यो णयौ इत्यञ् शारङ्गर्वाद्ययः इति ङीन् इति। सम्यक्। इदानीम् अग्रे अत्र कश्चन विचारः, अग्रिमा या पङ्क्तिः मूले पठनीया अस्ति तस्याः समन्वयनाय काचित् अवतरणिका उपनिबध्यते ग्रन्थकारेण। किं कथयति पश्यन्तु। नन्वत्र अतश्च इति अयः लुकि, ऐं कृतः खलु, केन कृतः? परश्वाद्यौधेयादिभ्यो णयौ इति पाञ्चमीकेन सूत्रेण कृतः। कथयति अतश्च इति अयः लुकि, लुकि सत्यपि टिड्ढाणय इति ङीपि, एवं खलु, टित् ढ अण् ऐ, नाम प्रत्ययलक्षणत्वं समाश्रित्य ङीपं करिष्यामः इति कथयति। एवं किल। अथवा सः लुप्तश्चेदपि ढक् तु तत्र अवशिष्यते एव, ढकः तु कथञ्चित् लोपः नास्ति।
अयः लुक् क्रियताम्, अयः लुकः अनन्तरं ढक् यः विहितः केन द्व्यचः इत्यनेन तस्य स्थाने ए आदेशः कृतः, ए आदेशरूपेण यः ढक् श्रूयमाणः वर्तते तस्य ढकः लुक् भवतु वा न वा? क्षन्तव्यः, तं ढकम् आश्रित्य टिड्ढाणय इत्यनेन ङीप् भवतु। अयः लुक् भवतु नाम तदभावेपि ङीपि सत्यपि तत्र यौधेयी शौक्रेयी इति रूपं लप्स्यते एव खलु, तदेव कथयति। टिड्ढाणय इति ङीपि यौधेयी शौक्रेयी इति सिद्धेः इह यौधेयादिग्रहणम् अनर्थकम्। इह नाम न प्राच्यभर्गादि यौधेयादिभ्यः इत्यस्मिन् सूत्रे। अत्र अयः अथवा तद्राजसंज्ञकस्य लुक् कर्तव्यः इति नास्ति। ढगन्तत्वात् ङीपि सति रूपद्वयस्यापि रूपसिद्धिः भविष्यति, यौधेयी शौक्रेयी अन्येषामपि, यत्र यत्र ढकः प्रसङ्गः वर्तते यौधेयादिगणे पठितेषु शब्देषु। एवं खलु। अतः कथयति, किं कथयति नाम अतश्च इति लुकित्विति मूले पश्यन्तु। अतश्च इति लुकितु ढगन्तत्वात् नाम ढकप्रत्ययान्तत्वात् ङीपि नाम ढकम् आश्रित्य यः ङीप् उत्पन्नः तस्मिन् ङीपि उदात्तनिवृत्तिस्वरः स्यात्। नाम ऐ सति एव उदात्तस्वरः भवति, ढकि सति तु उदात्तस्वर एव न भविष्यति यौधेयी शौक्रेयी इत्यनयोः प्रयोगयोः इति तत्र उच्यते। एवं खलु। उदात्तस्वरः अपेक्षितः, स च अयः ऐ अस्ति यदि तर्हि लप्स्यते, अयः यदि लुक् जातः तर्हि नैव लप्स्यते। तदेव कथयति व्याख्याता। उदात्तनिवृत्तीति अग्रे कथयति अनुदात्तस्य च यत्रोदात्तलोपः इत्युच्यते। इत्यनेन ङीप् उदात्तः स्यात्। एवं खलु। सिद्धान्ते तु अयन्तत्वात् ङीनि आद्युदात्तत्वम् इति भावः इति। नाम अनुदात्तस्य च यत्रोदात्तलोपः इत्यनेन ङीपः एव उदात्तत्वं स्यात्। ङीपः उदात्तत्वं नापेक्षितं। यौधेयी शौक्रेयी इत्यत्र तु अयन्तत्वात् ङीनि आद्युदात्तत्वम् इति भावः, नाम आद्युदात्तत्वम् अपेक्षितं यौधेयी शौक्रेयी इत्यनयोः। नाम आदिः यः स्वरः सः उदात्तसंज्ञकः अपेक्षितः। ङीप् यदि विधीयेत तर्हि अनुदात्तस्य च यत्रोदात्तलोपः इत्यनेन यौधेयी शौक्रेयी इत्यत्र यः अन्त्यः ङी श्रूयमाणः अस्ति ई रूपेण तस्य उदात्तत्वं स्यात्। तन्नेष्टम् अत्र तु आद्युदात्तत्वमेव अपेक्षितं, तच्च ऐ सति लप्स्यते। ऐ सति केन कथञ्च लप्स्यते तत्सर्वमपि अग्रे स्वरप्रकरणे विषयः भविष्यति स्फुटः। सम्यक्। अतः अत्र भर्गादिगणे पठितेभ्यः शब्देभ्यः यः तत्राचसंज्ञकः ऐ तस्य प्राप्तः लुक् अतश्च इत्यनेन सूत्रेण यः तस्य लुकः निषेधः वक्तव्यः एव, येन तत्र अयः स्थितिः तिष्ठतु, तं च अयम् आश्रित्य आद्युदात्तस्वरस्य प्राप्तिः भवतु। एतदर्थं तत्र न प्राच्य इत्यादि सूत्रे यौधेयादिग्रहणं कृतं वर्तते विचिन्त्य सूत्रकारेण इति आशयः। समीचीनम् इति एतावान् विशेषः
अस्मिन् सूत्रे भवति। अधुना वयम् अग्रिमं सूत्रं प्रविशामः। पश्यन्तु, इदानीं ग्रन्थकारः तत्र पादस्य अन्तिमं सूत्रम् इदं पठित्वा पादस्य मध्ये प्रविशन् अस्ति। नाम पादस्य मध्ये कानिचन सूत्राणि यानि वक्तव्यानि, तेषां सूत्राणां नाम यानि सूत्राणि त्यक्तानि सन्ति, एतावता न पठितानि सन्ति, तेषाम् उचितं प्रसङ्गं विज्ञाय अधुना तानि सूत्राणि कथयन्नस्ति। यद्यपि गतसूत्रं पादस्य अन्तिमं सूत्रमासीत्, परन्तु इदानीं पादस्य मध्ये तत्र 78तमं सूत्रं स्वीकृत्य ततः आरभ्य अणियोरनार्षयोः इति सूत्रादारभ्य तत्र दैवयज्ञे शौचिवृक्षि इत्यादीनि त्रिचतुराणि सूत्राणि अधुना अत्र अपत्याधिकारप्रकरणस्य अन्ते व्याख्यायमानानि सन्ति, उच्यमानानि सन्ति ग्रन्थकारेण। तत्र इमानि सूत्राणि ष्यङादेशविधायकानि सूत्राणि भवन्ति। चत्वारि अपि सूत्राणि ष्यङादेशविधायकानि सूत्राणि भवन्ति। तत्र प्रथमं सूत्रम् इत्थं भवति: अणियोरनार्षयोर्गुरूपोत्तमयोः ष्यङ्गोत्रे इति। तत्र पदविभागः द्रष्टव्यः आदौ। अण्योः इति षष्ठीविभक्तेः द्विवचनं भवति, प्रथमम् इदं च पदं भवति। द्वितीयं पदम् अनार्षयोः इति षष्ठीविभक्तेः द्विवचनं भवति, इदमपि पदम् अण्योः इत्यस्य विशेषणं भवति। ततः गुरूपोत्तमयोः इत्यपि षष्ठीविभक्तेः द्विवचनं भवति, अण्योः इत्यस्य द्वितीयं विशेषणं भवति। तृतीयं पदं भवति ष्यङ्। ष्यङ् इत्यत्र प्रथमा विभक्तिः एकवचनं च भवति, अयं ष्यङ् विधीयमानः। चतुर्थं पदं भवति गोत्रे। गोत्रे इति तत्र सप्तमी विभक्तेः एकवचनान्तं भवति। प्रकृते विग्रहः द्रष्टव्यः। अण्योः इत्यत्र इतरेतरयोगद्वन्द्वः वर्तते, अण् च इञ च। अण्यौ सम्यक्, तयोः अण्योः इति विभक्तिस्तु उक्ता एव। ततः अनार्षयोः इत्युक्तं खलु, न आर्षौ अनार्षौ, तयोः अनार्षयोः इत्यत्र नञ् तत्पुरुषः भवति। गुरूपोत्तमयोः इत्यस्य इदानीं विग्रहः द्रष्टव्यः। गुरु उपोत्तमं ययोः, तत्र भवन्तः जानन्ति एव गुरु नाम किम्। संयोगे गुरु दीर्घं च इति अस्माभिः पूर्वं पठितमस्ति। अतः कथमत्र विग्रहः क्रियते? गुरु उपोत्तमम्। उपोत्तमं नाम किं तद् वक्ष्यते। गुरु उपोत्तमं ययोः तौ गुरूपोत्तमौ इति। तयोः गुरूपोत्तमयोः इति। पुनः श्रूयताम्। गुरु उपोत्तमं ययोः तौ
तौ गुरूपोत्तमौ समीचीनं तयोः गुरूपोत्तमयोः इति नाम एतौ गुरूपोत्तमौ अपि अण्यौ एव भवतः। अतः तयोः गुरूपोत्तमयोः अण्योः इति नाम अण्योः इत्यस्य एव पदस्य विशेषणद्वयम् अस्ति। कीदृशयोः अण्योः इति चेत् अनार्षयोः, पुनः च कीदृशयोः अण्योः इति चेत् गुरूपोत्तमयोः अण्योः इत्यर्थः। सम्यक्। एतत् सूत्रं प्रति समर्थानां प्रथमाद्वा तद्धिताः स्त्रियाम् समर्थानां प्रथमाद्वा सत्यं स्वीकुर्मः, पश्यामः अग्रे। तद्धिताः स्त्रियां ज्ञाप्रातिपदिकात् इति एतत् सर्वमपि अत्र अनुवर्तते। इदानीं प्रविशामः व्याख्यां, पश्यामः च मूलम्। व्याख्याता किं कथयति आदौ तत् पश्यामः। त्र्यादीनाम् अन्त्यम् उत्तमम् इति मूले उक्तं खलु। किमुक्तं? मूले कथयन्नस्ति उत्तमं नाम किम् इति। तत्र कथयति त्र्यादीनाम् अन्त्यम् उत्तमम्। व्याख्याता कथयति तथा भाष्यादिति भावः, नाम उत्तमस्य एषः अर्थः भाष्ये उच्यते। नाम भाष्ये तत्र भिन्नाः नाम उत्तमशब्दस्य भिन्नाः अर्थाः वर्तन्ते लोके, व्याकरणशास्त्रे अपि। परन्तु व्याकरणशास्त्रस्य विशिष्टः एषः पारिभाषिकः शब्दः, यः उत्तमसंज्ञामपि विधत्ते, अथवा उत्तमः नाम कः इति भाष्ये तत्र उक्तं वर्तते। नाम कस्य उत्तमसंज्ञा भवति, कस्य वर्णस्य उत्तमसंज्ञा वक्तव्या, सा च अस्माभिः अधुना ज्ञायमाना वर्तते। तर्हि किमुच्यते? त्र्यादीनाम् अन्त्यम् उत्तमम्। तत्र त्र्यादीनाम् इत्यस्य कः अर्थः? अर्थात् यस्मिन् शब्दे अवरतः अर्थात् न्यूनातिन्यूनं त्रयः वर्णाः भवन्ति, अथवा ततोपि अधिकाः वर्णाः भवन्ति। अवरतः त्रयः वर्णाः तु तस्मिन् शब्दे अपेक्षिताः एव सन्ति, ततः न्यूनाः न। त्रयः, ततः अधिकः चत्वारः, पञ्च वा अथवा ततोपि अधिकाः वर्णाः भवितुम् अर्हन्ति। समीचीनं। तादृशशब्दस्य नाम यस्मिन् शब्दे त्रयः वा ततोपि अधिकाः वा वर्णाः भवन्ति, तादृशशब्दस्य अन्तिमः वर्णः यः भवति खलु, सः उत्तमसंज्ञकः भवति, अथवा तस्य नाम उत्तमः इति भवति। सम्यक्। अतः एव किमुक्तवान्? त्र्यादीनाम् इति। नाम त्र्यादयः ये सन्ति शब्दाः, येषु त्रयः वा वर्णाः अथवा ततोपि अधिकाः वा वर्णाः भवन्ति, तेषाम् उत्तम नाम तादृशानां तद् अन्त्यवर्णस्य उत्तम इति संज्ञा भवति। सम्यक्। नाम तस्मिन् शब्दे अन्तिमः वर्णः यः, सः उत्तमसंज्ञकः भवति इति भाष्यात् ज्ञायते। अग्रे कथयति तस्य समीपम् उत्तमम्, तस्य समीपम् उपोत्तमम् इति। मूले उक्तं तस्य समीपम् उपोत्तमं, नाम अन्त्यः यः वर्णः भवति सः उत्तमसंज्ञकः खलु। परन्तु तस्मिन् शब्दे न्यूनातिन्यूनं त्रयः वा ततोपि अधिकाः वा वर्णाः अपेक्षिताः सन्ति। त्रयः वा भवेयुः, चत्वारः, पञ्च वा भवेयुः। समीचीनं। तत्र अन्तिमः कः? उत्तमसंज्ञकः। अवधानेन श्रोतव्यमत्र, यतः अत्र अग्रे
महान् विचारः अस्ति। तदर्थम् सूत्रार्थः पूर्णतया स्पष्टः स्यात्। तर्हि अग्रे क्लेशः एव न भविष्यति, अनायासेन विषयः सर्वोऽपि बुद्धौ प्रवेक्ष्यति। समीचीनम्। आम्, तर्हि उपोत्तमं नाम किं कथितवान्? तस्य समीपम् उपोत्तमं नाम तस्य कस्य यत् उत्तमं वर्तते, उत्तमस्य समीपम् उपोत्तमं भवति इत्यर्थः। कथं समीपार्थः अत्र स्वीकृतः? तत्र कथयति व्याख्याता, सामीप्ये अव्ययीभावः इति भावः। नाम प्रकृते सामीप्यार्थे अव्ययीभावः वर्तते इति। क्व उपोत्तमं यथा उपकृष्णम्, उपदेवदत्तम् इत्यादीनि रूपाणि साधितानि, तद्वदत्रापि अव्ययीभावः वर्तते इत्यर्थः। सम्यक् उच्यते अग्रे, गुरु उपोत्तमं उत्तम समीपवर्ती। गुरु उपोत्तमम् अर्थात यत् गुरु उत्तम समीपवर्ती वर्तते। उत्तम समीपवर्ती इत्यस्य कः अर्थः? इति कस्य अर्थः इति चेत् उपोत्तमम् इत्यस्य अर्थः व्याख्यात्रा कृतः। अर्थात् पङ्क्तिः एवं पठनीया, गुरु उपोत्तमम् अर्थात् उत्तम समीपवर्ती नाम उत्तमस्य समीपवर्ती, ययोः तौ गुरूपोत्तमौ तौ कौ अण्यौ तयोः गुरूपोत्तमयोः अण्योः। एवं खलु इति विग्रहः। नाम एवं रीत्या अत्र विग्रहः क्रियते। अग्रे उच्यते, प्रातिपदिकात् इत्यधिकृतं षष्ठीद्विवचनेन विपरिणम्यते इति। सम्यक्। तत्र अतएव तत्र नाम प्रातिपदिकात् इति यदा आगतं तत्र षष्ठीविभक्त्या विपरिणामः क्रियते तस्य द्विवचनत्वेन। अत एव तत्र सूत्रार्थकरणसमये श्रवणं भवति। किं प्रातिपदिकयोः इति तद् अग्रे ज्ञास्यते। सूत्रार्थं पठिष्यामः वयम्। अग्रे कथयति, उपोत्तमगुरुवर्णकयोः प्रातिपदिकयोः इति लभ्यते। नाम उपोत्तमगुरुवर्णौ ययोः प्रातिपदिकयोः वर्तेते इति अर्थः लभ्यते। सम्यक्। कथयति, अण्योः इत्यनेन प्रत्ययग्रहणपरिभाषया अण्यन्तयोर्ग्रहणम् इति। नाम कीदृशयोः प्रातिपदिकयोः? अण्यन्तयोः प्रातिपदिकयोः गुरूपोत्तमयोः इति। यद्यपि गुरूपोत्तमौ अत्र नाम गुरूपोत्तमसंज्ञकौ अत्र गुरूपोत्तमसंज्ञके अत्र केचित् द्वे प्रातिपदिके स्तः। समीचीनं। परन्तु ते प्रातिपदिके अणीयन्ते अपेक्ष्येते। तत् कथं सूत्रार्थः लब्धः तत् उक्तमेव। यदा अण् इति कश्चन प्रत्ययः, इञ इति च कश्चन प्रत्ययः, प्रत्ययग्रहणे यस्मात् स विहितः तदादेस्तदन्तस्य ग्रहणम् इति परिभाषा अस्माभिः असकृत् श्रुता पठिता च पूर्वम्। सम्यक्। एवञ्च प्रत्ययः कस्य अन्ते भवति? प्रातिपदिकस्य अथवा कस्याश्चित् प्रकृतेः अन्ते खलु भवति प्रत्ययः। अतः अत्र तादृशं प्रातिपदिकं विवक्षितं यत् अणप्रत्ययान्तं स्यात्। किञ्च तादृशं प्रातिपदिकमपेक्षितं यद् इञप्रत्ययान्तं स्यात्। एवं खलु। तच्च
गुरुपोत्तमत्वम् अपि भजेत इति उच्यते। पूर्णतया स्पष्टता तु उदाहरणे भविष्यति, परन्तु कथं कथं सूत्रार्थः जायमानः वर्तते इति सर्वं श्रोतव्यम्। अग्रे कथयति, गोत्रे इत्येतत् अणयोः अन्वेति इति। गोत्रे इति यत् सूत्रे वर्तते तस्य अणयोः इत्यत्र अन्वयः वर्तते। सम्यक्। अनार्षौ इत्यस्य अर्थं कथयति, ऋषेः अविहितौ अनार्षौ, नाम एतौ अणियौ अनार्षौ स्याताम्। यतः ऋष्यर्थे तत्र विधानं कृतमस्ति खलु, यथा ऋष्यन्धकवृष्णिकुरुभ्यश्च इत्यादीनाम्। अतः ऋष्यर्थे अथवा ऋषेः अपत्याद्यर्थे एतौ अणियौ न स्याताम् इत्युच्यते। कथयति, इदमपि अणयोर्विशेषणम् इति पूर्वमुक्तमेव। नाम यथा गुरूपोत्तमयोः इति अणयोः इत्यस्य विशेषणं, तद्वत् अनार्षयोः इत्यपि अणयोः इत्यस्य एव विशेषणं भवति इति। सम्यक्। उच्यते अग्रे, स्त्रियाम् इत्यधिकृतम्। सम्यक्। तत्र भवन्तः अष्टाध्यायीं यदि पश्यन्ति, तत्र स्त्रियाम् इत्यस्य अधिकारे इदं सूत्रम् अन्तर्भवति। ततः अग्रे गोत्रावयवात् इत्यादीनि पठित्वा क्रौड्यादिभ्यश्च दैवयज्ञ इत्यादि पठित्वा ततः अनन्तरम् आरब्धं भवति किं, समर्थानां प्रथमाद्वा प्राग्दीव्यतोण्। यद्यपि तद्धिताः इत्यस्य अधिकारः अणयोः इत्यस्मात् सूत्रात् पूर्वं यूनस्तिः, ततः पूर्वं तद्धिताः इत्यतः आरब्धः एव वर्तते, परन्तु स्त्रियाम् इत्यस्य अनुवर्तनम् अपि अत्र वर्तते। अतः तस्य सोऽपि अधिकारः अत्र वर्तते एव। सम्यक्। नाम एषा व्यवस्था स्त्रीलिङ्गे एव वर्तते, स्त्रीत्वविवक्षायामेव वर्तते या व्यवस्था एतेन सूत्रेण उच्यमाना वर्तते अथवा अस्माभिः पठिष्यते। सम्यक्। अग्रे कथयति व्याख्याता, तदाह इति। नाम सूत्रार्थः द्रष्टव्यः। गोत्रे यावणीयावित्यादिना आदेशः स्यादिति। तत्र मूले सूत्रार्थं पठामः अधुना। गोत्रे यौ अणियौ, अत्र गोत्रं कीदृशं ग्राह्यं तदग्रे वक्ष्यत्येव। यतः अपत्याधिकारात् बहिर्भूतः एषः विषयः, अतः अपत्याधिकारात् बहिः गोत्रशब्देन किं गृह्यते इति भाष्यम् अस्माभिः पूर्वं, नाम भाष्यप्रामाण्यम् अस्माभिः पूर्वं दृष्टमेव वर्तते। तथापि अत्र कश्चन विशेषः यदि स्यात् तर्हि व्याख्यात्रा वक्ष्यते एव। समीचीनं। किं कथयति पश्यन्तु। सूत्रार्थं गोत्रे यौ अणियौ विहितौ, नाम गोत्रार्थे यः अण् यः च इञ विहितः, अनार्षौ, पुनः ऋष्यर्थेन, नाम ऋष्यन्धकवृष्णिकुरुभ्यश्च इत्यादि विषयः न स्यात् तत्र। तदन्तयोः गुरूपोत्तमयोः प्रातिपदिकयोः स्त्रियां श्यङादेशः स्यात्। तस्य अन्ते तत्र, नाम तत्र किमुक्तं, तदन्तयोः प्रातिपदिकयोः, तत्रापि प्रातिपदिकयोः इत्युक्तं खलु, तर्हि तस्य अन्ते विद्यमानः यः वर्णः भविष्यति अथवा प्रत्ययविशेषः भविष्यति, तेन तस्य स्थाने श्यङ् इति आदेशः एतेन सूत्रेण विहितः भविष्यति। सम्यक्। कथयति अग्रे, आदेशः स्यात् इत्यस्य अर्थस्फोरणं करोति।
स्थानषष्ठीनिर्देशात् आदेशत्वलाभः इति। नाम तत्र अणियोः अनार्षयोः गुरूपोत्तमयोः इत्यत्र सर्वत्रापि षष्ठी अस्ति। सा षष्ठी कीदृशी अस्ति? स्थानषष्ठी वर्तते, नाम तस्य स्थाने भविष्यति इति। समीचीनं। तर्हि इदानीम् अग्रे उच्यते गुरूपोत्तमयोः अणियोः अनार्षयोः, नाम सूत्रार्थं पश्यन्तु किमुक्तं। गोत्रे यौ अणियौ विहितौ अनार्षौ तदन्तयोः गुरूपोत्तमयोः प्रातिपदिकयोः स्त्रियां श्यङादेशः स्यात्। नाम एतावद्वचनेन उक्ते सति तु समग्रस्यापि प्रातिपदिकस्य स्थाने श्यङादेशः प्राप्तः, परन्तु सर्वस्यापि प्रातिपदिकस्य स्थाने श्यङादेशः यदि स्यात् तर्हि तु अनिष्टता स्यात्। प्रयोगाः अपेक्षिताः सन्ति अग्रे। तत्र कौमुदगन्ध्या, वाराह्या इत्यादयः प्रयोगाः अपेक्षिताः। तेषां सिद्धिः न स्यात्, केवलस्य श्यङः एव श्रवणं स्यात्। अतः तत्र उच्यते, तदेव व्याख्याता तदेव कथयति, ननु अण्यन्तयोः श्यङादेशः अयम् अनेकाल्त्वात् सर्वादेशः स्यात् इति। नाम समग्रस्य अपि प्रातिपदिकस्य स्थाने एषः आदेशः स्यात्। कुतः? यतः श्यङः किमवशिष्यते? या। तत्र शितकर्णस्य एकं प्रयोजनं, ङित्कर्णस्य अपरं प्रयोजनं। तत्र य अवशिष्यते। य च यः आदेशः सः अनेकाल् वर्तते। तत्र एकः अल् अस्ति य व्यञ्जनरूपः, अपरः अल् वर्तते अ स्वररूपः। अतः सर्वादेशः स्यात्। तर्हि सर्वादेशः यथा न स्यात् तदर्थं तत्र उच्यते निर्दिश्यमानस्यादेशाः भवन्ति इति परिभाषा अत्र मूलतः पठ्यमाना वर्तते। यद्यपि एषा परिभाषा अस्माभिः पूर्वमपि पठिता अस्ति, भवन्तः जानीयुः। मूले एव पूर्वमपि पठिता अस्ति, भवन्तः स्मरेयुः। तत्र शब्दाधिकारप्रकरणे जरायाः जरसन्न्यतरस्याम् इति सूत्रपठनवेलायां निर्दिश्यमानस्यादेशाः भवन्ति इति परिभाषा, अपि च एकदेशविकृतमनन्यवत् इति च परिभाषा तत्र पठिता अस्माभिः। निर्दिश्यमानस्यादेशाः भवन्ति इत्यपि पठिता। अतः अयं नूतनः विषयः अस्माकं कृते नास्ति इति अहं भावयामि। नाम यस्य निर्देशः कृतः वर्तते साक्षात् तस्य एव आदेशाः भविष्यन्ति। तेन अनया परिभाषया अनेकाल्शित् सर्वस्य इति सूत्रपरिभाषायाः बाधः भवति। तर्हि कथयति, तथा च अणियोः एव अयमादेशः इति भावः निर्दिष्टौ कौ स्तः सूत्रे? अणियौ। साक्षात् ययोः निर्देशः कृतः अस्ति। यदि तु साक्षात् अनयोः निर्देश एव न स्यात् तर्हि तु अङ्गीकुर्मः यत् अनेकाल्त्वात् सर्वस्यापि आदेशः प्रातिपदिकस्य स्थाने प्राप्तः स्यात्, परन्तु नैव। अयमादेशः तावत् अणियोः एव भवति इति। साक्षात् निर्दिश्यमानत्वात्, नाम साक्षात् अनयोः निर्देशः कृतः वर्तते। अतः तत्र निर्जरशब्दवेलायां या व्यवस्था पठिता तद्वदेव अत्रापि वर्तते। अतः तत्रत्यां व्यवस्थां भवन्तः पुनः दृष्ट्वा अत्र चिन्तनं करिष्यन्ति। सः अपि विषयः स्मृतः भवति, अत्रत्यः अपि विषयः स्पष्टः भवति। समीचीनम्। कथयति, ङिच्च इत्यन्तादेशः इति तु न युक्तम्। एवं खलु? नाम निर्दिश्यमानस्यादेशाः इत्यनेन अयः अणः अणः इयः च एव आदेशः भवति इति वक्तव्यापेक्षया
श्यङ् इति ङित् अस्ति एव खलु, अतः ङिच् इत्यनेन अन्त्यस्य एव आदेशः उच्यताम्। कथञ्चित् यत् प्रातिपदिकं साधयिष्यते तत् अणन्तम् इयन्तं वा भविष्यत्येव, स च अन्ते एव भविष्यति। अतः तस्य स्थाने एव तत्र श्यङ् इति आदेशः उच्यताम्। ङिच् इति परिभाषा अस्ति एव खलु इति चेत् न, तेन अन्तादेशः तु अत्र न वक्तव्यः, न युक्तः। कुतः कथयति, ङित्वस्य श्यङः सम्प्रसारणम् इत्यादौ चरितार्थत्वात् इति। नाम प्रकृते श्यङि यद् कृतं तस्य अन्यत्र चारितार्थ्यमस्ति। यदि अन्यत्र तस्य चारितार्थ्यम् एव न भविष्यत् तर्हि ङिच्च इत्यनेन प्रकृते अस्माभिः अन्त्यादेशः कर्तुं शक्यते स्म। परन्तु श्यङः सम्प्रसारणम् इत्यादिषु सम्प्रसारणविधिषु तत्र श्यङः ङित्करणं चरितार्थत्वं भजते। अतः तत्र चरितार्थः सन् अयं ङकारः अनुबन्धरूपः प्रकृते कार्यान्तरं विधातुं सामर्थ्यवान् न भवति। अत्र तस्य शक्तिः मन्थरा जायते। सोऽयञ्च विषयः अस्माभिः इतोपि विस्तरेण पठिष्यते तिङन्तप्रकरणे तुह्योस्तातङा शिष्यान्यतरस्याम्। अतः भवन्तः तत्र गत्वा, यदि तृतीयः भागः भवतां सविधे अस्ति, तत्र गत्वा तत्सूत्रं तत्र दृष्ट्वा तत्र पादटिप्पणीं लेखितुं शक्नुवन्ति। अत्रत्यं विषयं ज्ञात्वा अस्माभिः अपत्याधिकारे अणियोरनार्षयोर्रूपोत्तमयोः श्यङ्गोत्रे इत्यत्र कुतः ङिच्च इत्यस्य प्रवृत्तिः न, कुतः निर्दिश्यमानस्य आदेशाः भवन्ति इति परिभाषा तत्र कुतः अपेक्षिता। यद्यपि सर्वमत्र उक्तमेव, परन्तु तत्रत्यं विचारं पठित्वा अस्य विचारस्य इतोपि काचित् स्पष्टता अस्माकं लप्स्यते निश्चयेन। पुनः तुलना काचित् भविष्यति, तत्रत्यविचारे अत्रत्य च विचारे किमपि साम्यम् अस्ति वा, कियत् साम्यम् अस्ति वा, उभयोः तुलना, साम्यमयी तुलना युज्यते वा न वा इति काचित् स्पष्टता तत्र भविष्यति। अतः अवश्यमिदं कार्यं कुर्वन्तु, तदा भवतां काचित् स्पष्टता तत्र भविष्यति। भवतु नाम, तर्हि सद्यः ङिच्च इत्यनेन अन्तादेशः न, तस्य अन्यत्र चरितार्थत्वात्, अतः निर्दिश्यमानस्य आदेशाः भवन्ति इति परिभाषया एव अत्र व्यवस्था वक्तव्या। सा च व्यवस्था अणः इयः च स्थाने एव एते आदेशाः भवन्ति इत्येवं रीत्या अस्माभिः भवति वक्तव्या। एवं खलु। भवतु, इदानीं वयम् अग्रे प्रविशामः। व्याख्याता उदाहरणे प्रविशन्नस्ति, ततः पूर्वम् अस्माभिः मूले किमपि उक्तं तदपि द्रष्टव्यम्। शङावितौ अर्थात् श्यङि, श्यङ् योऽयं प्रत्ययः तस्मिन् षकारः ङकारः च इतसंज्ञकः वर्तते। उभयोः अपि अनुबन्धयोः तत्र शास्त्रे प्रयोजनम् अस्ति एव। अस्तु, सद्यः प्रकृतं विषयम् अनुसरामः। उदाहरणं साधनीयमस्ति। कौमुदगन्ध्या, तत्र कथयति व्याख्याता कुमुदगन्धेरिति। तत्र मूले कथयति कुमुदगन्धेः अपत्यं स्त्री कौमुदगन्ध्या इति। एवं तर्हि अस्माभिः परमप्रकृतितः आरभ्य कौमुदगन्ध्या इति रूपं साधनीयं वर्तते। अस्मिंश्च प्रयोगे सूत्रार्थः यः पठितः अस्माभिः, अणियोरनार्षयोः गुरूपोत्तमयोः श्यङ्गोत्रे इत्यस्य, तस्य सूत्रार्थस्यापि सङ्गतिः कर्तव्या अस्ति। एकैकस्य पदस्य एतेन उदाहरणसाधनेन पूर्णतया अस्माकं तत्र सूत्रार्थस्य स्पष्टता भविष्यति, अथवा सूत्रस्य
अर्थस्य परिज्ञानं भविष्यति। तत्र कथयति कुमुदगन्धः इव गन्धः यस्य इति विग्रहः। कस्य कुमुदगन्धेः इति कुमुदगन्धी इति शब्दः खलु आदौ निर्मातव्यः। कुमुदगन्धेः अपत्यं स्त्री, ततः परमेव खलु कौमुदगन्ध्या इति रूपं सिद्धं भविष्यति। अतः आदौ कुमुदगन्धी इति शब्दः साधनीयः। अयमपि शब्दः अस्माकं कृते नूतनः नास्ति। उपमानाच्च इति सूत्रपठनवेलायाम् अस्यापि अस्माभिः रूपसिद्धिः पूर्वं सम्यक् कृता वर्तते। तथापि पुनरपि अत्र व्याख्याता आरम्भात् कथयन् अस्ति। अतः वयम् एकमेकं विषयम् अवधानेन पठामः। पठितं विषयं च पुनः बुद्धौ आवर्तयामः। कथयति कुमुदगन्ध इव गन्धः यस्य इति विग्रहः। सम्यक्। सप्तम्युपमानपूर्वपदस्य बहुव्रीहिर्वाच्यः उत्तरपदलोपश्च इति बहुव्रीहिः। इदं वार्तिकमपि बहुव्रीहिसमासे अस्माभिः विस्तरेण पठितं। कथयति विग्रहः कः कृतः? कुमुदगन्ध इव गन्धः यस्य। तर्हि कुमुदगन्धसु गन्धसु इति विग्रहः भवति। सम्यक्। समासः प्रातिपदिकसंज्ञा सुबुलुक् किमवशिष्टं? कुमुदगन्धगन्ध इति अवशिष्टं। कुमुदगन्धगन्ध इत्यवस्थायाम् एतेन वार्तिकेन केन सप्तम्युपमानपूर्वपदस्य बहुव्रीहिर्वाच्यः उत्तरपदलोपश्च एतेन सूत्रेण कथयति पूर्वखण्डे उत्तरपदस्य गन्धशब्दस्य लोपश्च। नाम पूर्वगन्धगन्ध इत्यत्र पूर्वखण्डः कः? पूर्वगन्ध इति, अर्थात् पूर्वपदं किं? कुमुदगन्ध इति। तत्र खण्ड इति यद् उत्तरपदत्वेन विराजते तस्य लोपः गन्ध इत्यस्य, अर्थात् पूर्वगन्धगन्ध इत्यत्र मध्ये विद्यमानस्य गन्धशब्दस्य लोपः इत्यर्थः। किमवशिष्टं? कुमुदगन्ध। स्मरन्ति खलु रूपम्? उष्ट्रमुखमेव मुखं यस्य सः उष्ट्रमुखः इति पूर्वं रूपं पठितमासीत् खलु। अस्तु, अग्रे उच्यते तत्र किम्? उपमानाच्च इति इत्थं। सम्यक्। उपमानाच्च इत्यनेन कुमुदगन्ध इति शब्दे अन्ते विद्यमानः अकारः तस्य इत्थं किमायातं? कुमुदगन्धी। कुमुदगन्धिशब्दः सिद्धः। कथयति कुमुदगन्धेः अपत्यं स्त्री इति विग्रहे अण् इति। तर्हि का स्थितिः जाता? कुमुदगन्धि अग्रे कथयति यस्येचिति इकारलोपः। कुमुदगन्ध आदिवृद्धिः केन? तद्धितेषु चामादेः। कौमुदगन्ध इ नैव कौमुदगन्ध अ मेलनेन कौमुदगन्ध इति सिद्धं खलु। तत्र कथयति कौमुदगन्धशब्दः नाम अयं शब्दः सिद्धः। कथयति तत्र नाम कौमुदगन्ध इत्यस्मिन् शब्दे इदानीम् अस्माकम् अणियोरनार्षयोः इति सूत्रस्य प्रवृत्तिः इदानीम् आरब्धा। एतावता तु कौमुदगन्ध इति शब्दः एव साधितः अस्माभिः। कथयति तत्र धकारात् अणः अकारः उत्तमः। एवं खलु? अत्र त्रयादधिकाः वर्णाः अपि सन्ति एव। अतः अत्र उक्तं खलु पूर्वं किमुक्तं पश्यन्तु। एकैकम् इदानीं सूत्रार्थस्य एकैकस्यापि अत्र एप्लिकेशन् कुर्मः, प्रवृत्तिं कुर्मः। त्रयादीनाम् अन्त्यम् उत्तमं। तर्हि पश्यन्तु आदिशब्देन तत्र अधिकाः अपि वर्णाः गृह्यन्ते। तर्हि कुमुदगन्ध इत्यस्मिन् शब्दे अन्त्यः यः अकारः धकारात् अकारः, कथयति धकारात् अणः अकारः उत्तमः। कौमुदगन्ध इत्यस्मिन् शब्दे धकारोत्तरवर्तीयः अकारः सः कः इत्येतत् अणसः। अणः सकाशात् लब्धः सः। समीचीनम्। एवं खलु? तत्समीपवर्ती गुरुः कः?
गकाराद् अकारः इति तस्य समीपवर्ती गुरुसंज्ञकः कः वर्तते? कुमुदगन्ध इत्यत्र गकारोत्तरवर्ती अकारः यः वर्तते सः गुरुसंज्ञकः। समीचीनं। कुतः? संयोगे गुरु इत्युक्तेः यतः इतः परतः संयोगः अस्ति। कयोः वर्णयोः संयोगः अस्ति इति चेत् नकारधकारयोः वर्णयोः संयोगः वर्तते इति। समीचीनम्। अतः उत्तमसंज्ञकोऽपि लब्धः स च गुरूपोत्तमोऽपि वर्तते इति। सः अण्। अस्तु, अग्रे उच्यते न च अनुस्वारधकारव्यवहितत्वात्। तत्र गन्ध इत्यत्र यः नकारः श्रूयते खलु सः अनुस्वारात् लब्धः वस्तुतः परसवर्णादिविधाय। प्रक्रियायाम् आदौ अनुस्वारः भवति, तस्य नकारः परसवर्णत्वेन लभ्यते, अनुस्वारस्य यै परसवर्णः इति। अतः कथयति किं न च अनुस्वारधकारव्यवहितत्वात्। कथम् उत्तमसमीपवर्तित्वं गकाराद् अकारस्य इति वाच्यम्। एवं खलु? नाम उत्तमः कः? कौमुदगन्धे इत्यत्र विद्यमानः अन्त्यः अकारः। गकारोत्तरवर्ती अकारः यः वर्तते सः किं तस्य समीपवर्ती वर्तते वा? नास्ति इति वदेत् पूर्वपक्षी। कुतः? यतः मध्ये तु नकारः वर्तते, धकारः वर्तते, अर्थात् अनुस्वारस्य सकाशात् लब्धः नकारः वर्तते, पुनः धकारः अपि वर्तते। अतः अयं किम् अकारः यः गुरुसंज्ञकः वर्तते सः उत्तमस्य समीपवर्ती वर्तते वा? अर्थात् गकारात् परतः यः अकारः गुरुसंज्ञकः सः उत्तमसंज्ञकः यः वर्तते अ इति अन्त्यः तत्समीपवर्ती वर्तते वा? तत्समीपवर्ती तु धकारः वर्तते खलु। अतः नकारधकारयोः व्यवधानत्वात् अथवा अनुस्वारधकारयोः व्यवधानत्वात् कथं गकारोत्तरवर्ती अकारः उत्तमः अर्थात् समीपवर्ती स्यात्, गुरुसंज्ञकः समीपवर्ती स्यात् कस्य? उत्तमस्य। उत्तमः कः? धकारोत्तरवर्ती अकारः इति न वाच्यम् इति उच्यमानम् अस्ति तस्य कृते। नाम एतादृशी शङ्का न कर्तव्या। कुतः? यतः अत्र विद्यमानः यः अकारः गकारोत्तरवर्ती अकारः सः गुरुपोत्तमः एव। कथं? तर्हि मया या शङ्का कृता तस्याः कः उपायः इति चेत् तत्र उच्यते येन नाव्यवधानं तेन व्यवहितेऽपि इति न्यायेन। कथयति इति न्यायेन हलाव्यवधानस्य अदोषत्वात् इति। कोऽर्थः? नाम येन न अव्यवधानं नाम न व्यवधानं नाम निश्चयेन व्यवधानं भवत्येव येन, तेन व्यवहितेऽपि तत्र व्यवधानस्य अदोषः भवति। नाम तद्व्यवधानं व्यवधानत्वेन न परिगण्यते इति। कथयति न हि अणिपरे अव्यवहितः गुरुः क्वचिदस्ति इति। नाम अण् यदा परतः भवति तदा अव्यवहितः गुरुः क्वापि प्राप्तुं न शक्नोति भवान्। अण् प्रत्ययः परतः चेत् ततः पूर्वं यदि गुरुसंज्ञकः कश्चन प्राप्तव्यः तर्हि नितान्तम् अवश्यमेव तत्र मध्ये संयोगः अपेक्षितः, अन्यथा ततः पूर्वं गुरुसंज्ञकः नैव लप्स्यते। वा न वा? यदि मध्ये चिन्तयन्तु भवन्तः, अत्र मध्ये यदि संयोगः एव न स्यात् नकारधकारयोः तर्हि गकारोत्तरवर्ती अकारः गुरुसंज्ञकः भवितुमर्हति वा? कदापि न भवितुमर्हति। तर्हि भवन्तः चिन्तयेयुः किमपि तादृशं स्थलं स्यात् यत्र नकारधकारौ एव नाम मध्ये संयोगं विनापि वर्णाः गुरुसंज्ञकाः भवन्ति खलु। आ ई ऐ ए एतेषामपि गुरुसंज्ञा भवति एव खलु दीर्घञ्च इत्यनेन।
इति चेत् तादृशं स्थलं दुर्लभम् अस्ति चेदपि चिन्तयन्तु इ इति अस्ति चेदपि इ अणः अ अनयोः सन्धिकार्यं न भविष्यति वा? अवश्यं भविष्यति। अतः कथञ्चिदपि तत्र अणप्रत्यये परतः ततः पूर्वं गुरुसंज्ञकः संयोगं विना नैव लभ्यते, संयोगः अपेक्षितः एव मध्ये। अतः संयोगकारणादेव एषः गुरुः उत्पद्यते इति कृत्वा तादृशं व्यवधानम् अत्र व्यवधानत्वेन न परिगण्यते, दोषाय न भवति, अव्यवधानत्वेन एव परिगण्यते। कुतः? न्यायः अस्ति येन न अव्यवधानं, नाम निश्चयेन नै द्वयमस्ति अत्र, येन न प्राप्ते यो विधिरारभ्यते इति न्यायवत् नै द्वयमस्ति। अतः येन न अव्यवधानं तेन व्यवहितेपि, नाम तेन व्यवहिते सत्यपि तत्र व्यवधानस्य अदोषः भवति, नाम तद्व्यवधानं व्यवधानत्वेन नैव परिगण्यते इत्यर्थः। समीचीनं। तदेव उक्तवान्, न हि अणिपरे अव्यवहितः गुरुः क्वचित् अस्ति इति। एतावतीं प्रक्रियां वयं स्मृत्वा श्वः इतः अग्रे प्रवृत्तिं करिष्यामः। कौमुदगन्ध्या इत्यस्य रूपस्य सिद्धिः भविष्यति। सद्यः वयं मध्ये एव स्मः। इतोपि बहु किमपि अत्र अग्रे ज्ञातव्यं वर्तते, यद्यपि मुख्यः विषयः ज्ञातप्रायः। ततः अग्रिमेषु विषयेषु अस्माभिः प्रवेक्ष्यते। अद्यतनपाठस्य तावत् अत्रैव उपसंहरणं क्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितप्रकरणस्यास्य 44 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।